अथ श्री कालरात्रि स्तोत्रम्। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दनाघोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्कादिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत्कालरात्रिं सर्वकामसमृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दनाघोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्कादिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत्कालरात्रिं सर्वकामसमृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि, ललाटे सततं पातु तुष्टग्रहनिवारिणी, रसनां पातु कौमारी भैरवी चक्षुषोर्भम, कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी, वर्जितानि तु स्थानाभि यानि च कवचेन हि, तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्णा पुरा नग्ना खरा स्थिता, लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी, वामपादोल्लसल्लोह लताकण्टकभूषणा, वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। करालवन्दना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युन्माला विभूषितां, दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्, अभयं वरदां चैव दक्षिणोध्वाघः पारणिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा, घोरदंशकरालास्यां पीनोन्नतपयोधरां, सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती, कालमाता कलिदर्पध्नी कमदीशकुपान्विता, कामबीजजपान्दा कामबीजस्वरूपिणी, कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी, क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी, कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि, ललाटे सततं पातु तुष्टग्रहनिवारिणी, रसनां पातु कौमारी भैरवी चक्षुषोर्भम, कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी, वर्जितानि तु स्थानाभि यानि च कवचेन हि, तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्णा पुरा नग्ना खरा स्थिता, लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी, वामपादोल्लसल्लोह लताकण्टकभूषणा, वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता, नमस्तस्यै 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 नमो नमः। करालवन्दना घोरां मुक्तकेशी चतुर्भुजां, कालरात्रिं करालिङ्का दिव्यां विद्युन्माला विभूषितां, दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्, अभयं वरदां चैव दक्षिणोध्वाघः पारणिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा, घोरदंशकरालास्यां पीनोन्नतपयोधरां, सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पध्नी कमदीशकुपान्विता। कामबीजजपान्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानाभि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्णा पुरा नग्नाखरास्थिता। लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दनाघोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिङ्का दिव्यां विद्युन्मालाविभूषितां। दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम्। अभयं वरदां चैव दक्षिणोर्ध्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा। घोरदंशकरालास्यां पीनोन्नतपयोधरां। सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदाम्। ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती। कालमाता कलिदर्पध्नी कमदीशकुपान्विता। कामबीजजपान्दा कामबीजस्वरूपिणी। कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी। क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी। कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि। ललाटे सततं पातु तुष्टग्रहनिवारिणी। रसनां पातु कौमारी भैरवी चक्षुषोर्भम। कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी। वर्जितानि तु स्थानाभि यानि च कवचेन हि। तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्णा पुरा नग्नाखरास्थिता। लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी। वामपादोल्लसल्लोह लताकण्टकभूषणा। वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। करालवन्दनाघोरां मुक्तकेशी चतुर्भुजां। कालरात्रिं करालिं दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पारणिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्नाखरास्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिं दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पारणिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नाशिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानी कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्नाखरास्थिता। लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दनाघोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्कादिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत्कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्नाखरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दनाघोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्कादिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पार्णिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत्कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु। पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पारणिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रि श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी। एकवेणी जपाकर्ण पुरा नग्ना खरा स्थिता लम्बोष्ठी कर्णिकाकर्णी तैलाभ्यक्तशरीरिणी वामपादोल्लसल्लोह लताकण्टकभूषणा वर्धनमूर्धध्वजा कृष्णा कालरात्रिर्भयङ्करी। या देवी सर्वभूतेषु मा कालरात्रिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। करालवन्दना घोरां मुक्तकेशी चतुर्भुजां कालरात्रिं करालिङ्का दिव्यां विद्युन्मालाविभूषितां दिव्यं लौहवज्रखड्ग वामोघोर्ध्वकराम्बुजाम् अभयं वरदां चैव दक्षिणोध्वाघः पारणिकां मम। महामेघप्रभां श्यामां तक्षा चैव गर्दभारूढा घोरदंशकरालास्यां पीनोन्नतपयोधरां सुखप्रसन्नवदना स्मेरान् सरोरुहाम्। एवं सञ्चिन्तयेत् कालरात्रिं सर्वकामसमृद्धिदां ह्रीं कालरात्रि। श्रीं कराली च क्लीं कल्याणी कलावती कालमाता कलिदर्पध्नी कमदीशकुपान्विता कामबीजजपान्दा कामबीजस्वरूपिणी कुमतिघ्नी कुलीनर्ति नासिनी कुलकामिनी क्लीं ह्रीं श्रीं मन्त्रवर्णेन कालकण्टकघातिनी कृपामयी कृपाधारा कृपापारा कृपागमा। ॐ क्लीं मे हृदयं पातु पादौ श्रीकालरात्रि ललाटे सततं पातु तुष्टग्रहनिवारिणी रसनां पातु कौमारी भैरवी चक्षुषोर्भम कटौ पृष्ठे महेशानि कर्णौ शङ्करभामिनी वर्जितानि तु स्थानाभि यानि च कवचेन हि तानि सर्वाणि मे देवी सततं पातु स्तम्भिनी।